ॐ सहस्रशीरेखा पुरुखाः सहस्राक्षाः सहस्रपातु स भूमिगुं सर्वतस्पृतवात्यतिष्ठद्दशाङ्गुलम् पुरुख एवेदग्गुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वस्येशानो यदन्नेनातिरोहति एतावानस्य महिमा तोजायांश्च पुरुखाः पादोऽस्य विश्वाभूता नित्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयेत्पुरुखाः पादोऽस्येहा भवत्पुनः ततो विक्वं व्यक्रामत्सा शनानशने अभि ततो विराडजायत विराजो अधिपुरुखाः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुराः तस्माद्यज्ञाः सर्वभूताः संहृतं प्रेखदाज्यम् पशुस्तांश्च करे वायव्यानारण्याग्राम्याश्च ये तस्माद्यज्ञाः सर्वभूतरेचाः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्माद्यजुस्तस्मादजायत तस्मादश्वा अजायन्त ये केच भयादताः गावो जज्ञिरे तस्माज्जाता अजावयाः तञ्जज्ञाम्बरेहि प्रोक्षन् पुरुखन् जातमग्रताः तेन देवा अयजन्त साध्या रेखयश्च ये यत्पुरुखं यदधुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्यते ब्राह्मणस्य मुखमासीत् बाहुराजन्याः कृताः ऊरु तदस्य जदवैश्याः पदभ्यागुशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षो सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शीर्ष्णोर्द्यौः समवर्तत पद्भ्यां भूमदेशाः श्रोत्रात् तथा लोकान् अकल्पयन् यत्पुरुखेण हविखा देवा यज्ञमतन्वतो वसन्तोऽस्यासीराज्यङ्ग्रीक्ष्म इदमः शरद्धविः सप्तास्या सन्परिधय स्त्रीः सप्तसमिधाः कृताः देवा यदि यज्ञं तन्वान अवदधन् पुरुखं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्मा निप्रथमान्यासन् तेहनाकं महिमानाः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः
शान्तिरन्तरिक्षगु शान्तिः पृथिवी शान्तिरापः शान्तिरोषधया शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगु शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि सर्वेखां वा एकवेदाना पुरुषो यत्साम सर्वेखामेवैनमेतद्वेदाना पुरुषेण विकिञ्चति ॐ शान्तिः शान्तिः शान्तिर्शान्तिर्भवतु अमृताभिषेकोऽस्तु।